समुद्रसिंहाय सुगन्धपरिमलद्रव्याणि समर्पयामि। पूजार्थे पुष्पैः पूजयामि। भवाय देवाय नमः, शर्वाय देवाय नमः, ईशानाय देवाय नमः, पशुपतेर्देवाय नमः, रुद्राय देवाय नमः, उग्राय देवाय नमः, भीमाय देवाय नमः, महदो देवाय नमः, भवस्य देवस्य पत्न्यै नमः, शर्वस्य देवस्य पत्न्यै नमः, ईशानस्य देवस्य पत्न्यै नमः, पशुपतेर्देवस्य पत्न्यै रुद्रस्य देवस्य पत्न्यै नमः, उग्रस्य देवस्य पत्न्यै नमः, भीमस्य देवस्य पत्न्यै नमः, महतो देवस्य पत्न्यै नमः, गणपतये नमः, गणपतान्तिकाय नमः, ऊर्ध्वाय नमः, ऊर्ध्वलिङ्गाय नमः, हिरण्याय नमः, हिरण्यलिङ्गाय नमः, सुवर्णलिङ्गाय नमः, दिव्याय नमः, दिव्यलिङ्गाय नमः, भवाय नमः, भवलिङ्गाय नमः, शिवाय नमः, शर्वलिङ्गाय नमः, शिवाय नमः, शिवलिङ्गाय नमः, ज्वलाय नमः, ज्वललिङ्गाय नमः, आत्माय नमः, आत्मलिङ्गाय नमः, परमाय नमः, परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्य